श्रीगुरुभ्यो नमः। हरिः ओम्। अथ श्रीदुर्गामानसपूजास्तोत्रम्। उद्यचन्दनकुङ्कुमारुणपयोधाराभिराप्लावितां नानानर्घ्यमणिप्रवालघटितां दत्तां ग्रहाणाम्बिके आमृष्टां सुरसुन्दरीभिरभितो हस्ताम्बुजैर्भक्तितो मातः सुन्दरि भक्तकल्पलतिके श्रीपादुकामादरात्। देवेन्द्रादिभिरर्चितं सुरगणैरादाय सिंहासनं चञ्चतकाञ्चनसञ्चयाभिरचितं चारुप्रभाभास्वरम्। एतच्चम्पककेतकीपरिमलं तैलं महानिर्मलं गन्धोत्वर्तनमादरेण तरुणी दत्तं ग्रहाणाम्बिके। पश्चाद्देवि ग्रहाण शम्भुग्रहिणी श्रीसुन्दरी प्रायशो गन्धद्रव्यसमूहनिर्भरतरं धात्रीफलं निर्मलम्। तत्केशान् परिशोध्य कङ्कतिकया मन्दाकिनी स्रोतसि स्नात्वा प्रोज्ज्वलगन्धकं भवतु हे श्रीसुन्दरी त्वन्मुदे। सुराधिपतिकामिनीकरसरोजनाले धृतां सचन्दनसकुङ्कुम गुरुभरेण विभ्राजितां महापरिमलोज्ज्वलां सरसशुद्धकस्तूरिकां ग्रहाणवरदायिनी त्रिपुरसुन्दरी श्रीप्रदे। गन्धर्वामरकिन्नरप्रियतमा सन्तानहस्ताम्बुज प्रस्तारैरङ्घ्रियमाणमुत्तमतरं काश्मीरजापिञ्जरम्। मातस्भास्वरभानुमण्डललसत्कान्तिप्रदानोज्ज्वलं चैतन्निर्मलमातनोतु वसनं श्रीसुन्दरी त्वन्मुदम्। स्वर्णाकल्पितकुण्डले श्रुतियुगे हस्ताम्बुजे मुद्रिका मध्ये सारसनानितम्बफलके मञ्जीरमङ्घ्रिद्वये। हारो वक्ष्यसि कङ्कणौ क्वर्णत्कारौ करद्वन्द्वके विन्यस्तं मुकुटं शिरस्यनुदिनं दत्तोन्मदं स्तूयताम्। ग्रीवायां घृतकान्तिकान्तपटलं ग्रैवेयकं सुन्दरं सिन्दूरं विलसल्ललाटफलके सौन्दर्यमुद्राधरम्। राजत्कज्जलमुज्ज्वलोत्पलदल श्रीमोचने लोचने तद्दिव्यौषधिनिर्मितं रचयतु श्रीशाम्भवी श्रीप्रदे। अमन्दतरमन्दरोन्मथितदुग्धसिन्धुद्भवं निशाकरकरोपमं त्रिपुरसुन्दरी श्रीप्रदे। ग्रहाणमुखमीक्षतुं मुकुरबिम्बमाविद्रुमैर्विनिर्मितमदच्छिदे रतिकराम्बुजस्थायिनम्। कस्तूरीद्रवचन्दना गुरुसुधाधाराभिराप्लावितं चञ्चम्पकपाटलादिसुरभिद्रव्यैः सुगन्धीकृतं देवस्त्रीगणमस्तकस्थितमहारत्नादिकुम्भव्रजै अम्भशाम्भवि सम्भ्रमेण विमलं दत्तं ग्रहाणाम्बिके। कल्हारोत्पलनागकेसरसरोजाख्यावली मालती मल्लिकैरवकेतकादिकुसुमैरक्ताश्वमारादिभिः पुष्पैर्माल्यभरेण वै सुरभिणा नानारसस्रोतसा ताम्राम्भोजनिवासिनीं भगवतीं श्रीचण्डिकां पूजये। मौसी गुग्गुलचन्दना गुरुरजकर्पूरशैलेजैर्मार्ध्वीकैः सह कुङ्कुमैः सुरचितैः सर्पिर्भिरामिश्रितैः सौरभ्यस्थितिमन्दिरे मणिमये पात्रे भवेत्प्रीतैः धूपोऽयं सुरकामिनी विरचितं श्रीचण्डिके त्वन्मुदे। धृतद्रवपरिस्फुरद्रुचिररत्नयष्ट्यान्वितो महातिमिरनाशन सुरनितम्बिनी निर्मित सुवर्णचषकस्थितसघनसारवर्त्यान्वित स्तव त्रिपुरसुन्दरी स्फुरति देवि दीपो मुदे। जातिसौरभनिर्भरं रुचिकरं शाल्योदनं निर्मलं युक्तं हिङ्गुमरीचजीरसुरभिद्रव्यान्वितैः व्यञ्जनैः पक्वान्नेन सपायसेन मधुना दध्याजसम्मिश्रितं नैवेद्यं सुरकामिनी विरचितं श्रीचण्डिके त्वन्मुदे। लवङ्गकलिकोज्ज्वलं बहुलनागवल्लीदलं सजातिफलकोमलं सघनसारपूगीफलं सुधामधुरमाकुलं रुचिररत्नपात्रस्थितं ग्रहाणमुखपङ्कजे स्मृतमम्ब ताम्बूलकं शरत्प्रभवचन्द्रमस्फुरितचन्द्रिका सुन्दरं गलत्सुरतरङ्गिणी ललितमौक्तिकाडम्बरं ग्रहाणनवकाञ्चनप्रभवदण्डखण्डोज्ज्वलं महात्रिपुरसुन्दरी प्रकटमातपत्रं महत्। मातस्त्वन्मुदमातनोतु सुभगस्त्रीभिः सदान्दोलितं शुभ्रं चामरमिन्दुकुन्दसदृशं प्रस्वेददुःखापहं सद्योगस्त्यवशिष्टनारदशुकव्यासादिवाल्मीकिभिः स्वे चित्ते क्रियमाण एव कुरुतां शर्माणि वेदध्वनिः। स्वर्गाङ्गणे वेणुमृदङ्गशङ्खभेरीनिनादैरूपगीयमाना कोलाहलैराकलिता तवास्तु विद्याधरी नृत्यकला सुखाय। देवि भक्तरसभावितवृत्ते प्रीयतामिति कुतोऽपि लभ्यते तत्र लौल्यमपि सत्फलमेकं जन्मकोटिभिरपि न लभ्यम्। एतैः षोडशभिपद्यैरुपचारोपकल्पितैः यपरां देवतां स्तौति स तेषां फलमाप्नुयात्। इति दुर्गातन्त्रे दुर्गामानसपूजास्तोत्रं समाप्ता।